विवेकं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये करे रवियां परिवादयन्तीं कथा जपन्तीं प्रेममालां मलालपिष्टा संसन्निष्ठा सरस्वतीं तां शिरसा ननामि गजाननं भूतगणार्षेतं कपितजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं विद्यारविन्दे भवं भवानी शैतं नमामि तमेव माता च पिता तमेव बन्धुः सखा तमेव विद्याधरं तमेव ईश्वरं वन्दे देवा त्वमामि देवा पुरुषाभुवनस्तमस्तदिश्यस्परं निधामव्येतास्तमेदं च प्रं त्वया ततं विश्वोऽनन्तरूप वायुर्मोग्निर्वरुणशशाङ्कः प्रजापतिस्तं कपितामहर्षि मनो नमस्ते सहस्रकृत्या पुनस्तभूयो नमो नमस्ते।